विंशः परिच्छेदः ऐक्यस्थलान्तर्गतनवविधलिङ्गस्थलप्रसङ्गः अथ ऐक्यस्थलम् अगस्त्य उवाच स्थलभेदास्त्वया प्रोक्ताः स्थल भेदास्त्वया प्रोक्ताः शरणस्थल संश्रिताः शरणस्थल संश्रिताः ऐक्यस्थल ब्रूहि ऐक्यस्थलगतान् ब्रूहि स्थलभेदान् भेदान् गणेन्द्र मे स्थल गणेन्द्र मे श्रीरेणुक उवाच स्थलानां नवकं चैक्य स्थलानां नवकं चैक्य स्थलेस्मिन् परिकीर्त्यते स्थलेस्मिन् परिकीर्त्यते तत्स्वीकृतप्रसादैक्या स्वीकृत प्रसादैक्या स्थल स्थल मादौ प्रकीर्तितम् शिष्टोदनस्थलं चिष्टोदनस्थलं चराचरलय स्थलम् चराचरलयस्थलम् भाण्डस्थलम् ततः प्रोक्तम् भाण्डस्थलम् ततः प्रोक्तम् भाजनस्थलमुत्तमम् भाजनस्थलमुत्तमम् अङ्गालेपस्थलम् पश्चात् अङ्गालेपस्थलम् पश्चात् स्वपराज्ञस्थलं ततः स्वपराज्ञस्थलं ततः भावा भावविनाशं च भावा स्थलम् ततः ज्ञानशून्यस्थलम् दतः तदेषाम् क्रमशो वक्ष्ये तदेषाम् क्रमशो वक्ष्ये शृणुताप सलक्षणम् अथ स्वीकृत मुख्यार्थो लक्षणार्थश्च मुख्यार्थो लक्षणार्थश्च यत्र नास्ति चिदात्मनि यत् नास्ति चिरात्मनि विशृङ्खलतया तस्य विशृङ्खलतया तस्य प्रसादः स्वीकृतो भवेत् प्रसादः स्वीकृतो भवेत् मातृमेय प्रमाणादि मातृमेय प्रमाणादि व्यवहार संवित् साक्षात्कृतिं लब्ध्वा संवित् साक्षात्कृतिं लब्ध्वा योगी स्वात्मनि तिष्ठति योगी स्वात्मनि तिष्ठति अद्वैतबोधनिर्धूत अद्वैतबोधनिर्धूता भेदा योगिनः भेदावेशस्य योगिनः भेदा भेदा साक्षात्कृतमः संवृत् साक्षात्कृतमहासंवेद प्रकाशस्य क्व बन्धनम् प्रकाशस्य क्व बन्धनम् चिदात्मनि शिवे न्यस्तम् चिदात्मनि शिवे न्यस्तम् जगदेतच्चराचरम् जगदेत चराचरम् नायते तन्मयम् सर्वम् नायते तन्मयम् सर्वम् अग्नौ काष्ठादिकं यथा अग्नौ काष्ठादिकं यथा न भाति पृथ्वी न जलम् न भाति ी न जलम् न तेजो नैव मारुतः न तेजो नैव मारुतः नाकाशो न ना परं तत्त्वम् नाकाशो न ना परं तत्त्वम् शिवे दृष्टे दृष्टेचिदात्मनि शिवे दृष्टे दृष्टेचिदात्मनि ज्योतिर्लिङ्गे चिदाकारे ज्योतिर्लिङ्गे चिदाकारे ज्वलत्यन्तर् निरन्तरम् ज्वलत्यन्तर्निरन्तरम् विलीनं निखिलं तत्त्वं <laughs> विलीनं निखिलं तत्त्वं पश्यन् योगेन लिप्यते पश्यन् योगेन लिप्यते अन्तर्मुखेन मनसा अन्तर्मुखेन मनसा स्वात्मज्योतिषि चिन्मये स्वात्मज्योतिषि चिन्मये सर्वानप्यर्थविषयान् सर्वानप्यर्थविषयान् जुह्वन् योगी प्रमोदते जिह्वोगी प्रमोदते सच्चिदानन्द जलधा शिवे स्वात्मनि निर्मलः शिवे स्वात्मनि निर्मलः समर्प्य सकलान् भुङ्क्ते समर्प्य सकलान् भुङ्क्ते विषयान् तत् प्रसादतः विषयान् तत् प्रसादतः इति स्वीकृतप्रसादि स्थलम्